वराह पुराणम् सप्त सप्तचेतमोऽध्यायः अथ मेरुवर्णनम् चत्वारो मर्यादा पर्वताः तत्र मन्दराचल शृङ्गस्य क दम्बवृक्षवर्णनम् तद्भूतय गन्धमादनपर्वतस्त जम्बूपादपवर्णनम् तत्र कर्दम मुनेराश्रम पदञ्च तथैव ताम्राभस्य शैलस्य पतङ्गस्य चान्तरे महत्सरस्तस्य च मध्ये महाशिखरः तस्य चोपरि महारत्या तत्र विद्याधरपुरम् तत्र पुलोमणाम विद्याधर निवासस्थानम् तेषां परिमाणं च तथा विशालचलेन्द्रस्य श्वेतस्य चान्तरे सरस्तस्य पूर्वतीरे महाधाम्रवणम् तत्र देवादीनां निवास सुमूलाचलेन्द्रस्य वसुधारस्य चान्तरे बिल्वस्थली वसुधारत्नधारयोर्मध्ये किंशुकवनम् तत्र प्रतिमासमादित्यावतरणम् पञ्चकूटस्य कैलासस्य चान्तरे स्वर्गसोपानमिव भूमण्डलम् तद्विस्तारायतपरिमाणम् सुपार्श्वशिखिशैलयोर्मध्ये भौमशिलातलम् तस्य मध्ये त्रिंशत् योजनविस्तीर्णम् वह्निस्थानम् शैलवरयो कुमुदाञ्जनयोरन्तरे शतयोजनविस्तीर्णाम् मातुलुङ्गस्थली शैलयो पिञ्जरघौरयोरन्तरे नारायणायतनम् शुक्लपाण्डुरयोरन्तरे त्रिंशत् योजन विस्तीर्ण एकशिलोद्देश तत्फलरस सम्भूत जाम्भूणद सुवर्णवर्णनम् विपुलशृङ्गसम्भूताश्वत्थपादपवर्णनम् सुपार्श्वशृङ्गस्य न्यघ्रादपादपवर्णनम् तत्परिमाणम् च रुद्र उवाच यदेतत् कर्णिकामूलम् मेरोर्मध्यम् प्रकीर्तितम् तद्योजनसहस्राणि सङ्ख्यया मानसस्मृतम् चत्वारिंशत् तथा चाष्टौ सहस्राणि तु मण्डलैः शैलराजस्य तत्तत्र मेरुमूलमिति स्मृतम् तेषां गिरिसहस्राणाम् अनेकानां महोच्रयः दिगष्टौ च पुनस्तस्य मर्यादा पर्वताशुभाः जठरो देवकूटश्च पूर्वस्यां दिशि पर्वतो पूर्वपश्चायता वेता वर्णवान्तर्व्यवस्थितो मर्यादा पर्वतानेतान् अष्टानाहुर्मणीषिणः यो सौमेरुर्द्विजश्रेष्ठाः प्रोक्तकनकपर्वतः विष्कम्भांस्तस्य वक्ष्यामि शृणुध्वं गदतस्तुतान् महापादास्तु चत्वारो मेरोरथ चतुर्दिशम् यैर्न च चालविष्टब्धा सप्तद्वीपवती मही
दशयोजन सहस्रम् व्यायामस्तेषु शङ्क्यते तिर्यगोर्ध्वं च रचिता हरे तालतटैर्वृताः मनःशिलाधरिभिश्च सुवर्णमणिचित्रिताः अनेकसिद्धभवनैः क्रीडास्थानैश्च सुप्रभाः पूर्वेण मन्दरस्तस्य दक्षिणे गन्धमादनः विपुलपश्चिमे पार्श्वे सुपार्श्वश्चोत्तरे स्थितः तेषां शृङ्गेषु चत्वारो महावृक्षा प्रतिष्ठिताः देवदैत्याप्सरोभिश्च सेविता गुणसञ्चयैः मन्दरस्य गिरिशृङ्गे कदम्बो नाम पादपः प्रलम्बशाकाशिखरः कदम्बश्चैत्यपादपः महाकुम्भ प्रमाणेश्च पुष्पैर्विकचकेसरैः महागन्धवनोज्ञैश्च शोभित सर्वकालजैः समासेन परिवृतो भुवनैर्भूतभावनैः सहस्रमधिकं सोत गन्धेनापूरयन् दिशः भद्राश्वो नाम वृक्षोऽयं वर्षाद्रे केतु सम्भवः कीर्तिमान् रूपवाच्यैमान् महापादप पादपः यत्र साक्षाद्धृषिकेशः सिद्धसङ्घैर्निषेव्यते तस्य भद्रकदम्बस्य तत्ताश्ववदनो हरिः प्राप्तवांश्चामरश्रेष्ठः स हि स्थानं पुनः पुनः तेन चालोकितं वर्षं सर्वद्वीपधनायकाः यस्य नाम्ना समाख्यातो भद्राश्वेति न संशयः दक्षिणस्यापि शैलस्य शिखरे देवसेविते जम्बोसद्य पुष्पफला महाशाकोपशोभिता तस्याह्यते प्रमाणानि स्वादूनि च मृदूनि च फलान्यमृतकल्पाणि पतन्ते गिरे मूर्धनि तस्मात् गिरे वरश्रेष्ठा फलप्रस्यन्दवाहिनी दिव्याजाम्बूनदी नाम प्रवृत्ता मधुवाहिनी तत्र जाम्बूनदं नाम सुवर्णमणलप्रभम् देवालङ्कारमतुलम् उत्पन्नं पापनाशनम् देवदानवगन्धर्व यक्षराक्षस गुह्यकाः पपुस्तदमृतप्रख्यं मधुजम्बूफलस्रवम् साकेतोर्दक्षिणे वर्षे जम्बूर्लोकेषु विश्रुता यस्या नाम्ना समख्याता जम्बूद्वीपेति मानवैः विपुलस्य च शैलस्य दक्षिणेन महात्मनः जातशृङ्गेति सुमहान् अश्वत्थश्चेति पादपः महोच्छ्रायो महास्कन्धो नैकस्तत्त्वगुणालयः कुम्भप्रमाणैरुचिरैः फलैः सर्वर्तुकैशुभैः
मस्तक केतु केतुमालानाम् देव गंधर्व सेवितः केतुमाले ते विख्यातो नामना तत्र प्रकीर्तितः सन्निबोधत विप्रेन्द्रा निरुक्तं नाम कर्मणः क्षीरोदमथ निवृत्ते मालास्कन्धे निवेशिताः इन्द्रेण चैत्य केतोस्तु केतुमालस्ततः स्मृतः तेन च तिहीनं वर्षम् तेन तच्चिह्नितं वर्षम् केतुमालेति विश्रुतम् स्वपार्श्वस्योत्तरे शृङ्गे वटो नाम महाद्रुमः न्यग्रोधो विपुलस्कन्धो यस्त्रियोजनमण्डलः माल्यधाम कलापैश्च विविधैस्तु समन्ततः शाखाभिर्लम्बमाणाभिः शोभितसिद्धसेवितः प्रलम्बकुम्भसदृशैर्हेमवर्णैः फलैः सदा सह्युत्तरकुरूणां तु केतुवृक्षप्रकाशते सनत्कुमारावरजा मानसा ब्रह्मणसुताः सप्त तत्र महाभागाः कुरवो नाम विश्रुताः तत्र स्थिरगतैर्ज्ञानैर्विरजस्कैर्महात्मभिः अक्षय क्षयपर्यन्तो लोकप्रोक्तसनातनः तेषां नामाङ्कितं वर्षं सप्तानां वै महात्मनाम् दिविचेह च विख्याता उत्तरा कुरवत्सदा इति श्रीवराहपुराणे भगवच्छास्त्रे सप्तसप्ततितमोऽध्यायः।